Bye Kanha. Hello everyone, welcome back my channel Sneha Barik vlog. ଜୟ ମା ସମଲେଇ, ରାଧେ ରାଧେ। ଆଜି ଆଏ କଲଶ ଯାତ୍ରା। ଆମର ଇନୁ ପାରାୟଣ ହେସି, ସେନୁ ମା ବାପା କର୍ତ୍ତା ହେସନ୍। ତ ଏବେ କଲଶ ଯାତ୍ରା ଏ, ଆମେ ଯାଉଛୁ ସେନ୍କେ। ତ ଚାଲୁନ୍ ଦେଖମା। ନାନୀ ଯାଉଛନ୍, ମୁଇଁ ଯାଉଛେ ଆଉ ଆଗାଡ଼େ ନାନା ବି ଯାଉଛନ୍। ହାଇ ନାନା। ଆମେ ତିନି ଜଣ ଇହାଦେ ଯାଉଛୁ ସମଲେଇ ମନ୍ଦିରକେ। পাহাড় তলে খাই মহিমা তোর গাই গাই আসছো শরণ গুরু মহামহিমা। তোর পাহাড় তলে খাই মহিমা তোর গাই গাই আসছো শরণ গুরু মহামহিমা। মাতর নাকে গাগি গাগি গোমর দিন যাও সরি, মাতর নাকে জপি জপি গোমর দিন যাও সরি। भित्तो धावसा प्रभा मृगपते स्कन्दास्थिताभिसमां वन्याभिकरवारखेतविलस ध्वस्ताविरासेवितां हस्ते चक्रगदा शिखेटविशिखां चापं गुणमतर्जनीं बिभ्राणामनुलात्मिकां शशिधरां दुर्गा त्रिनेत्रां भजे। ॐ अम्बे अम्बिके अम्बालिके नमः। सहस्रस्वस्तिकां गङ्गेवासिने भगवती। रामायण पारायण समापन पर्यंत समापन भगवती मंत्र पुष्पांजलि समर्पयामि। बोलो समलेश्वरी माता की। भगवान विष्णु मंगलो माधव विष्णु माधव माधव हरेश्वरं साधवा। मोदे पिटिकी लगिनी तो मा। पंकज विष्णु। चिंता। ତ ସଭେଇଟା ରେଡ଼ି ହେଇଗଲେନ ଯିବାଲାଗି। ସଭେ ରେଡ଼ି ହେଇଗଲେନ। ଇନୁ ଗୋଟେ କୀର୍ତ୍ତନର ଗୋଟେ ଦଲ ଆସିଥିଲେ ଆଉ ବଜା ପାର୍ଟି ବି ଗୋଟେ ଆସିଥିଲେ। ବହୁତ ଖୁସି ଲାଗୁଛି। ତ ଏବେ ଆମେ ବାହାରି ଗଲୁ ଯିବାର ଲାଗି। ତ ଏବେ ଆମେ ପହଞ୍ଚି ଗଲୁ ନଦୀକି। ଏଠାନେ ଆମେ କଲସ ବୁଡ଼ାମୁ ଆଜି। ମୁଁ ଏନର ମା ବାପା ମେନ୍ କର୍ତ୍ତା ଅଛନ୍, ତ ଏବେ ମା ବାପା ପୂଜା କରିବେ ପହେଲା। यत्रागच्छ। दीपधाराय गन्धं सिन्दूरं समर्पयामि। दीपधाराय दुर्वावद्रिपत्राख्यतं पुष्पाणि विभूषितम्। ॐ भोदीपं देवरूपस्त्वं कर्मसाख्य विग्रहगृह यावत् कर्मं समाप्ति स्यात् तावत् त्वं सुस्थिरोद्भवम्। दीपधारायस्तां सुस्थिरोद्भवम्। काया शुद्धिप्राप्त्यार्थं त्रियाचमनं कुर्यात्। ॐ केशवाय नमः, माधवाय नमः, गोविन्दाय नमः। विष्णु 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 मंत्र उच्चारण पूर्वकम त्रिवारं पिबेद। नारायणाय हस्तप्रक्षालनम्। ॐ श्री गणेशाय विश्रुतनाम राम नाम महिमाञ्चित धाम भक्त वृन्द हृदयार्चित पूर्ति मङ्गलाय तनु मङ्गल मूर्ति वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। शिवन महागणाधिपतये मंत्रपुष्पांजलि समर्पयामि। बोलो गणेश महाराज की जय। ॐ दीपधाराय नमः। दीपधाराय आवाहयामि। अत्र आगच्छ। दीपधाराय गन्धं सिन्दूरं समर्पयामि। दीपधाराय अवतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। भवं भवानी सहितं नमामि। भवं भवानी सहितं नमामि। गङ्गा माताय धूपमग्रापयामि, दीपं दर्शयामि। धूपदीपान्ते अभ्यामासिदन्तरिक्षगो शशनद्यो समवर्ततं पद्भ्यां भूमिदिशो सूत्रा तथा लोकान्। गङ्गा माताय प्रार्थनं कुर्यात्। ॐ देवी सुरेश्वरी भगवती गङ्गे त्रिभुवन तारिणी तरल तरङ्गे शङ्कर मौळि विहारिणि विमळे मम मतिरास्तां तव पद कमळे भागीरथी सुखदायिनी मात तव जल महिमा निगमे ख्यातं नाहं जाने तव महिमानं पाहि कृपामयि मम ज्ञानं। पतित्वधारिणि गङ्गा जमुना च सरस्वती त्रिवेणी तीर्थरूपा च पापहारि पुनात्मां गङ्गा माताय मन्त्रपुष्पाञ्जलिं समर्पयामि। बोलो गङ्गा माता की जय। ॐ हुलाहुली दियो। पवन हनुमान की जय। उमापति महादेव की जय। गंगा माता की जय। गंगा सरस्वं गङ्गाभ्यन्तर कलशस्थापनं कुर्यात्। ॐ भूरस्य भूरस्य निद्रस्य विश्वधाया विश्वस्य भुवनस्य धत्ते पृथिवी भवेश्वरं धान्यमसि दिने देवान् दिने जज्ञो दिने जज्ञवते दिने वा जज्ञान्यं धान्यस्थापनम्। आदिग्रह कलशमयात्म विसन्धिः पुनर्जा निवर्तनसाम सहस्रचक्रधारा पयस्पतिपुनर्माभिषकाद्रीति कलशस्थापनम्। ॐ वरुणस्तो स्तम्भनमसि वरुणस्तो स्तम्भ संयमिस्त वरुणस्रुत सदन्यसि वरुणस्रुत सुतमासिकति कुम्भे जलपूरणं ओम तदंतर यथाय भागं वेशते। एवं पूर्णाधर्मिपरापत सुपन्ना पुनरापत भस्मेव विलापः समर्जं सतकृत इति पुण्यसराव स्थापनम् अस्वस्थवनि सदन पर्णमुपसिजुस्ता गोभाज्र किल्ला सतयछन्वत्पुरुष इति अम्रपल्लवदानं जाफलि निर्जाफला पुष्पाया च पुष्पे बृहस्पति प्रसदा स्थानमुञ्चन्तु हसनारिकं स्थापयामि। जस सामध्या पृथिवी जस चन्द्रा बृहस्पति जस भवस्य मार्पित जस मा प्रतिपद्यतां कलश यथा कलश जग्रवितम समर्पयामि आचमनिहं सदाः। जस सामध्या पृथिवी जस चन्द्रा बृहस्पति जस भवस्य मार्पित जस मा प्रतिपद्यतां कलश यथा भागं यथा चन्द्रस्य रोहिणी यथा सूर्यस्य छायां यथा उमा पशुपति यथा शान्तनो गङ्गा सम्पादते। ॐ कश्यपस्यं त्र्यायुषमजवदग्ने त्र्यायुषं यद्दिवानं त्र्यायुषं तन्मे अस्तु त्र्यायुषं दीर्घायत्वाय बलाय वर्चसे। ॐ विष्णु पुण्यं पुण्यं पुण्यमेवमस्तु नित्यापयामि मुच्यतां। गोब्राह्मणेभ्यो शुभं भवतु राज्ञप्रयाणं शान्तिर्भवतु। काश्यपगोत्रेण समीरगौतमया बलमम पदभार्यायं गीता गोवती समर्भयात कुमार कुमारी स्नेहा गोवती सानिया गोवती सपरिवाराणां सबन्धवानां सकुटुम्बानां सर्वारिष्ट शान्त्यार्थं सर्वेषां बरगडवासिनाम् अञ्चलवासिनां तलिपडावासिनाम् उपस्थितानाम् अनुपस्थितानाम् आवाहन वृद्धवनितानां मनोरिष्ट कामना सिद्ध्यार्थं कोटिजन्मार्जित सर्वपाप क्षयपूर्वकं श्रीरामचन्द्राय सपरिवाराय चरणारविन्दकृते अद्य रामायण पारायण प्रारम्भ समापन पर्यन्त निर्विघ्न समापन प्राप्त्यार्थं कलश संस्थापन करणार्थं कर्मारम्भं क्रियते। यदित्यादि तारवार ग्रहण क्षेत्राणमृत युगमस्तु सर्वे नवग्रहा सम्यक् रूपेण एकादशस्था फलता भवन्तु। शुभं भवतु शुभं भवतु शुभं भवतु। अनन्तरपात्रं गृहीत्वा संकल्पं कारयेत्। नमः श्री विष्णु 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 गङ्गे च यमुने चैव भूते सकलकल्याणं भाजनजप्रियायते पुरुषोत्तमाय नित्यप्रियामि सर्वहरि द्वारका निलयाच्युतं गोविन्द पुण्डरीकाक्षरक्षमां शरणागत नमस्ते विष्णु विष्णु अद्ययः पुण्याय वैशाखमासे ओम यथा पण्डितवासरे अनुराधारामदेशनेत्रेश्वरासि भास्करे विचारचन्द्रवसेम एवं तथा स्थानवस्थिते शुभोमादि ग्रहजोगलग्न करण मुहूर्तकाल सुकेश एवं पूर्वोक्त विधि विशेषण दृष्टायां पुण्याय शुभपुण्यनिध काश्यप गोत्र समीर गुप्तमया बलमम तद्भार्यामि गीता गोपति सगर्भयाद कुमार कुमारी स्नेहा गोति सानिया गोति सा प्रतिनिधित्वेन अहं सपरिवारेण सर्वेषां भक्तजनानां भक्तजनानां वरवरवासिनां अञ्चलवासिनां रामचन्द्राय सपरिवाराय चरणारविन्दवृते मा भगवती समलेश्वरी देवी चरणारविन्दवृते रामायण पारायण प्रारंभ समापन पर्यंत कलश आवाहन करणार्थं संकल्पमिहं करिष्ये। अस्मिन् संकल्पिते कर्मणि सिद्धिरस्तु यावन्त वेदः तन्मे मनः संकल्पमस्तु। ओम शान्ताकारं भुजगशयनं विश्वाधारं गगनसदृशं मेघवर्णं स्वाङ्गं लक्ष्मीकान्तं कमलनयनं योगिर्विद्यानुगम्यं वन्दे विष्णुभयहरं सर्वलोकैकनाथं मन्त्रहीनं क्रियाहीनं भक्तिहीनार्थजीवनं जगपूजितं मया देव परिपूर्णं ततस्तमे आवाहनं न जानामि तवार्चनं पूजा कर्म न जानामि क्षम्यतां परमेश्वराञ्जलिं समर्पयामि। बोलो श्यावर रामचंद्र की जय, हनुमान की जय, गणपति महादेव की जय, महाराज की जय, भगवान की जय, ईश्वरी माता की जय, माता की जय, बिहारी लाल की जय, जय हो। अधर्म का विनाश हो, कार्यों में सद्भावना हो, विश्व का कल्याण हो, माता की जय हो, सनातन धर्म की जय, संत समाज की जय, आनंदे कवा हरि बोल, मनोकामना पूर्ण आनंदे कवा हरि बोल, दुःख जाय सुख प्राप्ति आनंदे कवा हरि बोल, कालकंठ दूर आनंदे कवा हरि बोल, सुकृष्टि करंतु आनंदे कवा हरि बोल, पारायण प्रारंभ समापन पर्यंत निर्विघ्न समापन आनंदे कवा हरि बोल। साई भागं मङ्गलं भगवान् विष्णु मङ्गलं। না না গো। ବହୁତ ଭଲ ଲାଗୁଛେ, ବହୁତ ଖୁସି ଲାଗୁଛେ। ବହୁତ ଲୋକ କଲଶ ଧରିଛନ୍। ତାପରେ ଆମେ ସମଲେଇ ମନ୍ଦିରକେ ପହଞ୍ଚିଲା ପରେ କଲଶରେ ପୂଜା କରାହେଲା। ତାପରେ ଏବେ ଆମେ ଭୋଗ ଖାଉଛୁଁ। ତ ମୁଇଁ ମୋର୍ ବ୍ଲଗ୍କେ ଇନୁ ଏଣ୍ଡ କରୁଛେଁ। ଲାଇକ୍, କମେଣ୍ଟ, ସେୟାର, ସବସ୍କ୍ରାଇବ୍ କରବାର୍ କିଏ ବି ନାଇଁ ଭୁଲବେ। ରାଧେ ରାଧେ, ଜୟ ମା ସମଲେଇ।